श्री आञ्जनेयस्तोत्रम्। महेश्वर उवाच, शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं। तप्तकाञ्चनसङ्काशं नानारत्नविभूषितम् उद्यद्वालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुराक्षितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनताबन्धं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च ददानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं द्रुतटक्कं नमाम्यहं सुरासुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम्। एवं ध्यायेन्नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। इति मा संहितायाम् आञ्जनेयस्तोत्रम्।